నారాయణీయం దశకం 30. శక్రేణ సంయతి హతోపి బలిర్మహాత్మా శుక్రేణ జీవితతను క్రతువర్ధితోష్మా విక్రాంతిమాన్ భయ నిలీన సురాం త్రిలోకీం చక్రే వసే సతవ చక్రముఖాదబీతః పుత్రార్తిదర్శన వసాదదితిర్విషణ్ణా తం కాశ్యపం నిజపతిం శరణం ప్రపన్నా त्वत्पूजनं तदुदितं हि प्रयोव्रताख्यं साद्वादशाहमचरत् स्वयि भक्तिपूर्णा तस्या वधौ त्वयि निलीनमतेरमुष्याः श्याम चतुर्भुजवपु स्वयमाविरासीः नम्राञ्जतामिह भवत्तनयो भवेयं गोप्यं मदीक्षणमिति प्रलपन्नयासीः त्वं काश्यपे तपसि सन्निदत्तदानीं प्राप्तोऽसि गर्भमदितेः प्रणुतो विधात्रा प्रासूत च प्रकटवैष्णवा दिव्यरूपं साद्वादशी श्रवणपुण्यदिने भवन्तं पुण्याश्रमं तमभिवर्षति पुष्पवर्षैः हर्षाकुले सुरगणे कृततूर्यघोषे बद्ध्वाञ्जलिं जय जयेति नुतः पितृभ्यां त्वं तत्क्षणे पटुतत्तमं वटुरूपमादाः तावत् प्रजापतिमुखैरुपनीयमौञ्जी दण्डाजिनाक्षवलयादिभिरच्यमानः देदीप्यमान वपुरीश कृताग्निकार्यः त्वं प्रास्थिता बलिगृहं प्रकृता स्वमेधं गात्रेण भावि महिमोचितगौरवं प्राक् व्यावृण्वतेन धरणीं चलयन्नयासीः छत्रं परोष्मति धरणार्धमिवा दधानो दण्डं च जनेष्विव सन्निधातुं तां नर्मदोत्तरतटे हयमेधशालाम् आसेदुषित्वैरुचा तव रुद्धनेत्रैः भास्वान् किमेष दहनोऽनुसनत्कुमारो योगीनुको यमिति शुक्रमुखैः सशङ्के आनीतमासु भृगुभिर्महसाभिभूतैः त्वां रम्यरूपमसुरः पुलकावृताङ्गः भक्त्या समेत्य सुकृती परिणिज्य पादौ तत्तोयमन्वधृतमूर्धने तीर्थतीर्थं प्रह्लादवंशजतया क्रतुभिर्द्विजेषु विश्वासतोऽनुतदिदं दितिजोऽपि लेभे यत्ते पदाम्बुगिरिशस्य शिरोभिलाल्यं सत्वं विभो गुरुपुरालय पालयेता. ఇక్కడ నారాయణ అఖిల గురు చెప్పకూడదు.